वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। सर्वेषाम् आगतानां पुनः स्वागतं करोमि। सम्प्रति महाकवेः कालिदासस्य रघुवंशमहाकाव्यस्य प्रथमस्य सर्गस्य अध्ययनं प्रचलन् अस्ति। एतावत् पर्यन्तं 62 श्लोकानाम् अध्ययनम् अस्माभिः समाप्तम्। सुदक्षिणा दिलीपयोः सन्ततिः नास्ति। सन्तानकामयमानः तौ दम्पती स्वकुलगुरोः वसिष्ठस्य आश्रमं गतवन्तौ। आतिथ्यक्रियायाः अनन्तरं गुरु वसिष्ठः दिलीपं पृच्छति, राज्ये सर्वं कुशलं किम् इति। एतस्य प्रश्नस्य उत्तरं वाग्विदानां वरः नृपतिः धनपतिः दिलीपः कथं ददाति इति वयं पश्यामः। पञ्चभिः श्लोकैः राज्ये कथं कुशलमस्ति इति विज्ञापयति। उपपन्नन्ननु शिवं सप्तस्वङ्गेषु यस्य मे देवी नामानुषीणाञ्च प्रतिहर्ता त्वमापदाम्। मम राज्ये सर्वं कुशलमेव भवेयुः। किमर्थं न भवेत्? यतो हि देवेभ्यः आगतानां मानुषेभ्यः आगतानाम् आपदां नमस्ते महोदय। सर्वानां प्रतिहर्ता त्वमेव असि इति कवि दिलीपः वसिष्ठं प्रत्युत्तरं ददाति। इदानीम् एकैकेन उदाहरणेन अपि सः वदति। इदानीं मनुष्येभ्यः आगतानाम् आपदां कथं वसिष्ठः निवारयति इति। तव मन्त्रकृतो मन्त्रैर्दूरात् प्रशमितारिभिः प्रत्यादिश्यन्त इव मे लक्ष्य पृष्ठलक्षभिदशराः। हे मंत्रकृतः, मंत्राणां कृतवान् मंत्रकृत इति प्रातिपदिकं, मंत्राणां रचयिता। हे मंत्रकर्तुः, तव मंत्रैः मम अरयः दुरात् एव नष्टा भवन्ति। अहं तु केवलं मम चक्षुषोः समीपं यत् आगच्छति अहं तं हन्तुं प्रयत्नं करोमि। मम शराः प्रत्यक्षं लक्ष्यं भिन्दन्ति, परन्तु त्वं तव मंत्रैः दुरातेव मम अरयः विनश्यन्ति। अतः तव मंत्राणाम् अपेक्षया मम शराः किञ्चित् न्यूना भवति। अत्र वसिष्ठस्य मंत्राणां वर्चस्वः दिलीपः प्रदर्शयति। पुनः इदानीं शत्रवः आक्रमणं कुर्वन्ति चेत् तस्य रक्षणं वसिष्ठः करोति इति दिलीपः वदति। परन्तु यदा दैवी आपदः आगच्छति तेभ्यः अथवा तस्य रक्षणं कथं करोति इति दिलीपः वदति। हविरावर्जितं होतस्त्वया विधिवदग्निषु वृष्टिर्भवति सस्यानाम् अवग्रहविशोषिणाम्। त्वया विधिवत् अग्निषु आवर्जितं हविः वृष्टिरूपेण पुनः भूमौ पतति। किमर्थं पतति? यदा वृष्टिः न भवति चेत् तस्य अभावेन शुष्काः भवन्ति, ये वृक्षाः शुष्काः भवन्ति। इदानीं तस्य अवग्रहः नष्टः जातः। यदा वृष्टिः भवति तर्हि तस्य प्रतिबन्धः नष्टः भवति। अतः तस्य सस्यानां तादृशानां सस्यानां कृते तव हविः वृष्टिर्माध्यमेन भवति इति एतावत् पर्यन्तम् अस्माभिः पठितम्। इदानीं अग्रे वयं पश्यामः।
सर्वे द्रष्टुं शक्नुवन्ति खलु? आं आं महोदय। महोदय। आं महोदय। अहमेव न शक्नोमि, एतेन वारं वारं मया प्रष्टव्यम्। अस्तु। 63rd completed महोदय। 63rd श्लोक completed। अहं 2 मासानन्तरम् अद्य एव स्वागतम्। आगतवती महोदय। 63rd का श्लोकः आसीत्? आं 63rd करणीयः भवति। अस्तु। पुरुषायुषजीविन्यो निरातङ्का निरीतयः यन्मदीयाः प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम्। पुरुषायुषजीविन्यो निरातङ्का निरीतयः यन्मदीयाः प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम्। इदानीं दिलीपः वदति पुरुषस्य आयुः अस्माकं कृते पुरुषस्य आयुः 100 वर्षाणि इति कथ्यन्ते। मम प्रजाः 100 वर्षाणि जीवितुं योग्याः, परन्तु केन कारणेन योग्याः? तव वर्चसः एव इति शक्यते। परन्तु केवलं 100 वर्षं जीवामः इति न, अलिति अलं न, अस्माकम् आतङ्कः भवेयुः खलु। मम प्रजाः निरान्तकाः सन्तः जीवनं यापयन्ति। आतङ्कः नास्ति, कोऽपि भयः नास्ति। पुनः निरीतयः, ईतयः इत्युक्ते प्रकोपः। यष्टा व्याधयः भवेयुः, अतिवृष्टिः भवति, अनावृष्टिः भवति, दुर्भिक्षः भवति, मृत्युः भवति, एतादृशाः ईतयः भवन्ति। तर्हि निर्गता ईतयः इति निरीतयः। प्रजाभ्यः ईतयः निर्गताः, आतङ्कः विहिताः। ते सर्वाः मम प्रजाः शतायुषं जीवन्ति, मम मदीयाः। तस्य हेतु भवतः ब्रह्मतेजः इति कवि वदति। कवि अत्र दिलीपस्य माध्यमेन वदति। इदानीम् एककं श्लोकं कृत्वा भवन्तः सर्वे पठेयुः। पुरुषायुषजीविन्यो निरान्तका निरीतयः यन्मदीयाः प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम्। का पठति आदौ? अहं पठामि वा महोदय? हाँ, पठतु। हाँ, म्यूट् अस्ति, अन्म्यूट् भवन्तु। पुरुषायुषजीविन्यो जकार नास्ति, ध्यानेन पश्यन्तु। पुरुषायुषजीविन्यो निरातङ्गा निरीतयः यन्मदीया प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चनम् त्वद्ब्रह्मवर्चसम्। यथा त्वत् अधिकं ब्रह्मवर्चसं भवति तर्हि झष्टो भवति त्वद्ब्रह्मवर्चसम्। हेतुस्त्वद्ब्रह्मवर्चसम्। पुनः एकवारं गायन्तु कृपया। आं महोदय। पुरुषायुषजीविन्यो निरातङ्गा निरीतयः यन्मदीया प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम्। उत्तमं। कृष्णप्रिया भगिनी। नमस्ते महोदय। स्वागतम्। पुरुषायुषजीविन्यो निरातङ्का निरीतयः यन्मदीयाः प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम्। ब्रह्मवर्चसं। पुनः एकवारं। यन्मदीयाः प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम्। ब्रह्म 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 ब्रह्म
ब्रह्म वर्चसम् आशुतोष महोदय भवान् वदतु एकवारं। नमस्ते महोदय। नमस्ते, स्वागतम्। पुरुषायुषजीविन्यो निरातङ्का निरीतयः यन्मदीयाः प्रजास्तस्य हेतुस्त्वब्रह्मवर्चसम्। उत्तमम्। दक्षा भगिनी पठितुम् इच्छति वा? आम्। जीविन्यो निरातङ्का निरीतयः यन्मदीयाः प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम्। उत्तमम्। यदा यन्मदीयाः अनन्तरं प्रजा आगच्छति चेत् विसर्गस्य उपध्मानीय भवति। उपध्मानीय, आमाम्, उपध्मानीय। यन्मदीयाः प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम्। हेतुस्त्वद्ब्रह्मवर्चसम्। उत्तमम्। मनोरमा भगिनी। पुरुषायुषजीविन्यो निरातङ्का निरीतयः यन्मदीयाः प्रजास्तस्य उत्तमम्। पुरुषायुषजीविन्यो निरातङ्का निरीतयः यन्मदीयाः प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम्। अन्य कोऽपि वक्तुम् इच्छति वा? भवानी महोदय वदतु। पुरुषायुषजीविन्यो निरातङ्का निरीतयः यन्मदीयाः प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम्। वर्चसम्। उत्तमम्। अहं वदामि। हाँ, पद्मावती भगिनी वदतु। यस् मैम। पुरुषायुषजीविन्यो निरातङ्का निरीतयः यन्मदीयाः प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम्। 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 त्वद्ब्रह्मवर्चसम्। त्वत् नास्ति, त्वद् दकार भवति। यस सर। हेतुस्त्वद्ब्रह्मवर्चसम्। हेतुस्त्वद्ब्रह्मवर्चसम्। उत्तमम्। इदानीं पदच्छेदः कर्तुं शक्नोति का दृष्ट्वा? पद्मावती अहं भगिनी। करोमि वा महोदय? न, पद्मावती भगिनी करोति। यदा शक्यते चेत् वीडियो उद्घाटयतु। one minute sir। वीडियो किधर है मालूम नहीं। कोई बात नहीं, आप ऐसे करिए। ओके सर। पुरुष आयुष जीविन्यः निरातङ्का निरीतयः। निरातङ्कः व्याकरणविषयम् अनन्तरं पठामः। ओके सर। इदानीं पदच्छेदः एव करणीयः। ओके ओके ओके। निरीतयः मन्मदीयाः प्रजाः। मन्मदीया नास्ति खलु? मन् नास्ति अत्र। सर यन् सारी सर, I can't see properly। या यन्मदीयाः प्रजाः। यत् यन् से यत् सारी यत् मदीयाः अधिकं मदीयाः प्रजाः तस्य हेतुः त्वत् ब्रह्मवर्चसम्। ब्रह्म प्लस वर्चसम्। ब्रह्मवर्चसम्। केयूर महोदय संधि विषये वदति वा? पश्यतु, अन्म्यूट् भूत्वा वदतु। पुरुष आयुष सवर्ण दीर्घ संधि इति हाँ अस्तु, वक्तुं शक्नोति, परन्तु समस्तपदम् अस्ति। तस्मिन्
सन्धेः वर्तते समस्तपदमस्ति इति हा वदतु, चिन्ता मास्तु। पुरुषायुष जीवन्योः निरान्तक किमर्थं? विसर्गस्य वदतु वदतु। विसर्गस्य लोप उत्वं भवति। लोपः न वक्तव्यः खलु। अत्र लोपः कुत्र कथम् आगच्छति इति वदतु। विसर्गस्य उत्वं जीविन्यः इति पदमस्ति खलु। जीविन्योः इति पदं नास्ति, जीविन्यः। जीविन्यः अधिकं निरातङ्काः। जीविन्यः निरातङ्काः विसर्गस्य उत्वं गुणादेश यन्मदीय यत् इतोपि अस्ति महोदय, इतोपि अस्ति। निरातङ्काः निरितय विसर्गस्य लोप निरातङ्काः निरितय। भवान् जानाति वा कथं लोपः आदिष्टः? सोरि, कथं लोपः भवति? विसर्गस्य लोपः कथं भवति? निरातङ्काः कारणम् अहं न जानामि। कारणं तु ज्ञातव्यं भवति खलु, केन कारणेन भवति इति तु वक्तव्यम्। अत्र स्वरः कुत्र विद्यते? निरान्तकाः अनन्तरं निरीतयः। अनयोः मध्ये स्वरः कुतः? अधिके हस् विसर्गस्य लोपः पूर्वम् भवति। आकारः अस्ति, अतः विसर्गस्य लोपः केवलं भवति। विसर्गस्य आदौ आकारः अस्ति तेन कारणेन न भवेत्। विसर्गस्य अनन्तरं स्वराः भवेयुः अथवा मृदुव्यञ्जनानि भवेयुः। अत्र नकारः मृदुव्यञ्जनमस्ति, तेन कारणेन विसर्गस्य ऊत्वं भूत्वा अनन्तरं तस्य गुणादेशः भवति। हसि च इति सूत्रम्। When we are doing sandhi, we must know why it is happening. Every time, that is the reason I am asking why it is happening. विसर्गस्य उत्वम् अभूत्, परन्तु केन कारणेन अभूत् इति अस्माभिः ज्ञातव्यं भवति। इदानीं किन्तु पूर्वपदमेव निरातङ्क इति निर् इति पदमस्ति, तस्य कारणम् अत्र जीविन्यः इति विसर्गस्य उत्वं भवति। नकारः अस्ति, तत्र नकारः आदौ विसर्गः अस्ति खलु, तत्रापि विसर्गस्य उत्वं भूत्वा गुणादेशः अभूत्, परन्तु अस्य आकारः अस्ति, अत्र लोपः अभवत्। अस्तु महोदय। There we have a gunadesha and here we have a visargasya lopaha, because there is an a here. A and visarga and any swara after akar and visarga or any mridu vyanjanam. Okay. So the akara, the visarga will get a lopa. Balakaha gachanti. So we can say balaka gachanti. इदानीं यन्मदीयाः यत् मदीयः अनुनासिक संधि। उत्तमं। प्रजास्तस्य प्रजाः तस्य तकारादेशः। अन्य कोऽपि मा वदतु कृपया। प्रजाः तस्य I don't know what this is called, but विसर्गस्य किं भवति? स भवति। सकारादेशः। सकारादेश, ओके। हेतुस्तव सेम हेतु तव सकारादेश। त्वत् ब्रह्मचर्य जस्त्व संधि। त्वत् अस्ति, अनन्तरं ब्रह्मवर्चसं, यतः तत् तकारस्य दकारादेशः भवति। दकारादेशः, परन्तु त्वत् ब्रह्मवर्चसम् इति समस्तपदम्। ओके, धन्यवादः।
पश्यतु एक उपमान्य प्रजाः अरे यन् मदीयाः उपमान्य विसर्गस्य हाँ यन्मदीयाः प्रजास्तस्य अत्र पश्यतु पुरुष अधिकम् आयुष पुरुषायुष सवर्ण दीर्घ संधिः जीविन्यः अधिकं निरान्तकाः विसर्गस्य उत्वम् अधिकं गुणादेशः पुनः निरान्तकाः अधिकं निरीतयः विसर्गस्य लोपः यत् अधिकं मदीयाः अनुनासिक संधिः तकारस्य नकारादेशः मदीयाः अधिकं प्रजाः विसर्गस्य उपध्मानीयः विकल्पेन भवति यदा लेखन समये विकल्पेन आगच्छति परन्तु यदा वयं श्लोकस्य पारायणं कुर्मः निश्चयेन करणीयम् प्रजाः अधिकं तस्य विसर्गस्य सकारादेशः हेतुः अधिकं त्वद्ब्रह्मवर्चसं विसर्गस्य सकारादेशः एतस्मिन् कापि शङ्का अस्ति वा न महोदय अस्तु सामान्यार्थः यथा पूर्वमुक्तं दिलीपः वदति मम राज्ये सर्वाः प्रजाः 100 वर्षाणि जीवन्ति मम राज्ये प्रजानां किमपि भयं नास्ति मम राज्ये प्रजानां कोऽपि उपद्रवः नास्ति एतस्य सर्वस्य कारणं वसिष्ठस्य ब्रह्मतेजः एव अस्तु अत्र निरातङ्काः निरीतयः निरातङ्काः इत्युक्ते न कोऽपि भयः भवति भयात् मुक्तः निरीतयः प्रकोपेभ्यः मुक्तः गृहे किमपि व्याधिः अस्ति व्याधिग्रस्त एक वा द्विजनाः जनद्वयं भवति तर्हि व्याधिः भवति प्रकोपः न उच्यते खलु यदा एकस्मिन् ग्रामे सर्वे जनाः अथवा अधिकं जनाः किञ्चित् व्याधिग्रस्तः भवेयुः तत्र इति वदामः यदा सम्प्रति वर्षत्रयं पूर्वं कोविड रोगाग्रस्तः सर्वाः प्रजाः भवन्ति खलु अभवन् अतः इति नाम्ना ज्ञायते तादृशं यथा अनावृष्टिः भवति अतिवृष्टिः भवति आफ्रिका देशे समस्त भूखण्डे वयं सामान्यतः पश्यामः यत् तत्र दुर्भिक्षं भवति बहु ते भोजनं न प्राप्यन्ते हे गुरो मदीयाः प्रजाजनाः यदि पुरुषायुषं शतवर्षजीविन्यः 100 वर्षाणि जीवितुं योग्याः 100 वर्षजीविनः इत्युक्ते जीविन्यः अत्र प्रजाः अस्ति अतः स्त्रीत्वं द्योतयितुम् इकारान्त शब्दः 100 वर्षजीविन्यः भयरहिताः अतिवृष्ट्यादि प्रकृति प्रकोपेभ्यः रक्षिताः च सन्ति तर्हि तत्र हेतुः मनीषा त्रणटा आखा मरचा काढी आपजो પછી वसिष्ठस्य व्रत हवन वेद पाठानां कारणेन प्रजानां सुखमयं जीवनम् आसीत् नान्यत् किञ्चित् कारणम् अत्र भवतः ब्रह्मतेजसा अस्मत्क्षात्रतेजः रक्ष्यते इति अर्थः क्षत्रियत्वम् अस्माकं क्षत्रियत्वम् अपि भवान् एव रक्षति भवतः मंत्रतेजसा ब्रह्मतेजसा एव अस्माकं क्षात्रत्वमपि रक्ष्यते यदा राष्ट्रे समृद्धिः भवति तर्हि कारणं भूतं किं भवेत् तस्य ब्रह्मवर्च ये कुलगुरुः भवति वा ये पुरोहिताः भवन्ति ये गुरवः सन्ति तेषां सम्यक् मार्गदर्शनेन तथा च राज्ञः अथवा तस्य सैनिकानां ये राज्यभटाः सन्ति तेषाम् अनयोः सम्बन्धेन एव राज्ये समृद्धिः भवति
यदा ते सम्यक् कार्यं कुर्वन्ति, स्वेषां कार्यं कुर्वन्ति, अतः राज्ये समृद्धिः भवन्ति। सर्वे अवगन्तुं शक्यते खलु? एतस्मिन् कापि शङ्का अस्ति चेत् कृपया पृच्छन्तु। हाँ महोदय, यह श्लोके प्रजा शतवर्ष जीवेत् इति कः शब्दः? पुरुषायुष जीविनी इति प्रजा अस्ति। अस्माकं कृते इति मन्यते यत् पुरुषस्य आयुः शतवर्षाणि इति। So by use of Purushayusha, by using that word, he has indicated that my subjects are living up to 100 years. Okay. So we have calculated, or we have derived that at that time people were living up to 100 years. So Purushasya ayuhu tavat paryantam te jivanti. English meaning that my subject live full period of human life, and that they are free from fears and are never visited by public calamities, prakopebhyah itayah, is all due to the virtue of your spiritual power. अवगम्यते वा? अन्वयार्थं एकैकां पदानां परिचयं वयं प्राप्नुमः। मदीयाः प्रजाः, मम प्रजाजनाः, दिलीपस्य सम्बन्धाः, मदीयाः सम्बन्धाः। यत् पुरुषायुष जीविन्यः, यत् वर्षशतं जीवन्ति, शतं वर्षाणि जीवितुं योग्याः, निरातङ्काः, यत् निर्भयाः सन्ति, भयरहिताः, निरीतयः सन्ति, उपद्रवरहिताः, यत् आदिवृष्ट्यादिभिः प्रकृति प्रकोपेभ्यः मुक्ताः सन्ति, free from all calamities. तस्य हेतुः, तस्य कारणं त्वत् ब्रह्मवर्चसं, त्वत् वृत्य अध्ययन संपद एव, भवतः ब्रह्मतेजः एव. The only reason that my praja or my subject are living 100 years without any fear or any calamity, suffering from any calamities, is because of your Brahma Tejaha only. We have nothing else to do. अवगम्यते वा खलु? इदानीं वाक्यविश्लेषणं विभक्तिं पश्यामः। क्रियापदानि अत्र भवति, अस्ति, सन्ति अस्माभिः अध्याह्रियते। विभक्ति प्रथमा विभक्तौ प्रजाः, कीदृशी प्रजाः? पुरुषायुष जीवन्यः प्रजाः. This is becomes the adjective of प्रजाः. पुनः कीदृशी प्रजाः? निरातङ्काः. कीदृश्यः, न दृशी न दृश्यः प्रजाः, निरातङ्काः प्रजाः. पुनः कीदृश्यः प्रजाः? निरीतयः प्रजाः. So these are all विशेषण of प्रजाः. अस्तु, पुनः मदीयाः. कीदृशाः? कीदृश्यः मदीयाः इति द्वितीया भवेत्। ब्रह्मवर्चसः, ब्रह्मवर्चसम् इति द्वितीया अस्ति। अहं किञ्चित् हेतुः अपि प्रथमा भवति। हाँ हाँ, हेतुः षष्ठी न महोदय? हेतु शब्दः षष्ठी प्रथमा एव भवति। अत्र किं भवति? हेतु भवति इति अन्वयः करणीयः। अत्र तत् ब्रह्मवर्चसं प्रथमा एव भवेत् अथवा द्वितीया भवेत्, किञ्चित् क्लेशः अस्ति मम मनसि। अस्तु, वयं पश्यामः। अत्र प्रजाः
पुरुषायुषजीविन्यः निरातङ्काः निरीतयः मदीयाः हेतुः। द्वितीय त्वद्ब्रह्मवर्चसम्। षष्ठी महोदय तस्य। ब्रह्मवर्चसम् इति वसिष्ठमुनेः विशेषणपदं न महोदय? ब्रह्मवर्चसः ब्रह्मवर्चः इति भवेत्। तेजसः तेजसः इति ब्रह्मवर्चसः। वर्चः वर्चसि वर्चांसि, परन्तु अत्र सकारान्त शब्दं महोदय वर्चस्स। सकारान्त शब्द वर्चः द्वितीया विभक्ति एव। वर्चसम् द्वितीया विभक्ति। अस्तु। प्रजाः पुरुषायुषजीविन्यः निरान्तकाः निरातङ्काः निरीतयः मदीयाः हेतुः। एतानि सर्वाणि पदानि प्रथमा विभक्तौ सन्ति। त्वद्ब्रह्मवर्चसम् द्वितीया, षष्ठी तस्य। हेतु इति पदेन सह द्वितीया तृतीया पंचमी भवेत्, परन्तु हेतु इति पदं प्रथमा विभक्तौ अस्ति। अत्र आकाङ्क्षाक्रमः वयं पश्यामः। भवति अथवा अस्ति इति अस्माभिः अध्याह्रियते। कः अस्ति? हेतुः अस्ति। कथं भूतः हेतुः? त्वद् ब्रह्मवर्चसम्। So how does it happen? Because of your ब्रह्मवर्चसः और ब्रह्मतेजः। इदानीं सन्ति इति अपि अध्याह्रियते। काः सन्ति? प्रजाः सन्ति। कीदृश्यः प्रजाः? मदीयाः प्रजाः। पुनः कीदृश्यः प्रजाः? निरीतयः प्रजाः। पुनः कीदृश्यः प्रजाः? निरातङ्काः प्रजाः। पुनः कीदृश्यः प्रजाः? पुरुषायुषजीविन्यः प्रजाः। These are all विशेषण of प्रजाः। अस्तु। अन्वयः कथं भवति? मदीयाः प्रजाः यत् पुरुषायुषजीविन्यः निरातङ्काः निरीतयः सन्ति तस्य हेतुः तद् ब्रह्मवर्चसम् अस्ति। Within bracket we can write अस्ति। इदानीं पश्यन्तु व्याकरणंशः समासः। पुरुषायुषजीविन्यः, पुरुषस्य आयुः पुरुषायुषम्, षष्ठी तत्पुरुष समासः। पुरुषायुषं जीवितुं शीलं यासां ताः, इनि प्रत्यय भवति। शीलं यस्य अस्ति, अभ्यासः यस्य अस्ति। दीर्घ ईकारान्तः पुरुषायुषजीविनी इति शब्दः स्त्री प्रथमा विभक्तौ बहुवचनान्त शब्दः। यदि पुल्लिंगे स्यात्, यदि अस्ति चेत् पुरुषायुषजीवन् जीविन् इति प्रतिपादितं भवति, जीविन्। परन्तु अत्र प्रजाः अस्ति तस्य विशेषणत्वेन ईकारान्त स्त्री शब्द अस्माभिः प्रयोक्तव्यम्। निरातङ्काः, निर्गतः आतङ्कः याभ्यः ताः, बहुव्रीहि समासः। From whom the fear has been taken out or gone, they have become fearless. निर्गतः आतङ्कः याभ्यः ताः प्रजाः। आकारान्त स्त्रीलिंग प्रथमा विभक्ति बहुवचनान्त रूपम्। प्रादि बहुव्रीहि समासः। निर्गतः इति मध्यमपदलोपिः इति वक्तुं शक्यते वा? But this is Madhyam Padlopi, this is a Bahuvrihi Samasa. You see the complete Padam, Viratankaha ityukte kim, Yasmat Atankaha Nirgataha. We are denoting that Praja. We are not defining the Atanka. We are defining the Prajaha. Tasmat atva Tabhyaha Atankaha Nirgataha. Pradi Bahuvrihi Samasa. अस्तु। निरीतयः, निर्गताः इतिभ्यः इति, निर्गताः इतिभ्यः इति प्रादि तत्पुरुष। Here
इट इज तत्पुरुष समास. केवलं प्रजाः अत्र नास्ति, केवलं निर्गताः इतिभ्य. सो हियर इट इज यूज्ड इज एन तत्पुरुष समास. निरीतय, निरीतयः, निर्गताः इति, इतिभ्यः इति प्रादि तत्पुरुष समास. So when you see the difference in pradi tatpurusha and pradi bahuvrihi, the pradi tatpurusha is just denoting something that which is from that the prakopaha or the has been taken out. And here niratankaha is defining that person or persons from whom the bhaya has been taken off. इकारांत स्त्रीलिंग निरीति शब्दः प्रथमा बहुवचनं निरीति. यत् अव्ययं मदीयाः मम एताः. अस्मद् यदा समासः समस्तपदं भवति तत्र अस्मत् पदस्य छ आदेशः भवति, मदादेशः भवति. आकारांत स्त्रीलिंग प्रथमा विभक्ति बहुवचनं. तद्धितान्तपदं छ प्रत्यय अस्मत् शब्देन सह छ प्रत्यय भवति. यदा कोविदस्तरे एतादृशानि पदानि भवन्ति तद्धितेषु प्रजाः प्रकर्षेण जायन्ते इति प्रजाः. आकारांत स्त्रीलिंग प्रथमा विभक्ति बहुवचनं. प्रजाः तस्य दकारांत तत् सर्वनाम शब्दः पुल्लिंग षष्ठी एकवचनं. हेतुः उकारांत पुल्लिंग प्रथमा एकवचनं. त्वत् ब्रह्मवर्चसं. ब्रह्मणः वर्चः इति ब्रह्मवर्चः तं ब्रह्मवर्चसं षष्ठी तत्पुरुषः. तव ब्रह्मवर्चसम्. अत्रापि त्वत् इति आदेशः अभवत्. सकारान्तः ब्रह्मवर्चस शब्दः नपुंसकलिंग प्रथमा एकवचन. अत्रापि प्रथमा एकवचन लिखितमस्ति मया. कदाचित् प्रथमा स्यात्, कदाचित् द्वितीया स्यात्, अहं पुनः द्रक्ष्यामि. इदानीमहं प्रथमा एव स्थापयामि. सर्वे अवगन्तुं शक्यते वा? Sorry, what is the meaning of prakarshena in praja? प्रकर्षेण जायन्ते इति प्रजाः सम्यक् रीत्या जायन्ते इति. Like we just use the word prashamitaah, prashamitarayah. We have just read the word prashamita. Durat prashamitaribhi. So durat eva prakarshena shamitaah. So by samyak ritya jayante. Here jayante is born. जायन्ते इत्यर्थे उत्पन्न. उत्पन्नाः, समुत्पन्नाः. समुत्पन्न. इतयः यथा उक्तम् अतिवृष्टि अनावृष्टिः मूषिकाः माउसेस, शलभाः कीटाः, शुकाः parrots, अत्यासन्नश्च राजानः. So those kings whose armies are just nearby our Sima, the Rajyasya Sima. So there is always a chance of their attacking at any time. So there is a prakop, there always a constant tension or constant fear in the mind that they may attack anytime. So when there are someone else's army is just lying nearby in the border, so we have to be very careful and we are always in sort of stress. So this is called iti. Shadete itayas smritaha. So these are 6 types of itis what we have been prescribed.
अतिवृष्टि, अनावृष्टिः, मूषिकाः, शलभाः, शुकाः and अत्यासन्नाश्च राजानः. Six type of Atyasannah, which is nearby. Their army who was very nearby our Sima, our boundary, Rajyasya, our kingdoms. Kamandakah. Kamandakah is some sort of a poet, just like Amar Kosha, Kamandakah. They have written different smrutis. For this Kamandakah iti vadati. Atankah iva va. न कामन्दकः जनस एक नाम अस्ति, व्यक्ति विशेषस्य नाम अस्ति. ते यानि सर्वाणि आतङ्कानां ये सर्व. हाँ, ईतयः इति कथिता. So he has, Kamandaka is a name of a person who has defined what are these iti. 6 type of itis he has described. Ativrushtihi, anavrushtihi, excess of rain and shortage of rain. Then mouses, there are so many mouses, so there are the chances of the grains being destroyed. Similarly, shalabaha, kitaha, shukaha, parrots, and the kings, armies of the kings who are very nearby a boundary of our kingdom. So these are all called itayaha. किमर्थम् अत्र शुकाः इति पदमस्ति महोदय? शुकाः धान्यं शुकाः नाशयन्ति. धान्यं नश्यन्ति, खादन्ति खलु शुकाः. आम् आम्. तेन कारणेन धान्यानि नष्टानि भवन्ति. महोदय, वृष्टि का कोई दूसरा मीनिंग है संस्कृत में? कोई वर्षा, वृष्टि, वर्षा, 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 मुझे वो मीनिंग पता है. और कुछ है? सिर्फ वर्षा ही है? क्योंकि बहुत सारे अर्थ होते हैं संस्कृत. नहीं, इसमें वृष्टि का यही है. अच्छा. वृषते, वृष धातु से वर्षा होती है. वर्षयति रूप आपका होता है, वृष धातु है. मेरी मातृभाषा तेलुगु है. हमारे तेलुगु में जो भी कोई अगर कुछ भिन्न तरह से करता है, मतलब ज्यादा करेगा या कुछ कम करेगा, उसे हम अतिवृष्टि अनावृष्टि बोलते हैं. तो इससे कुछ इसलिए अतिवृष्टि, देखिए वृष्टि हम लोग वर्षा के हिसाब से गिरेंगे, रेन. इफ देयर इज एन एक्सेस ऑफ रेन, that is also a problem. If there is shortage of rain or there is no rain at all, then there is a problem. So both of them, ati sarvatra varjayet. There is a ukti called ati. If anything is ati, then it has to be abandoned. Yes, yes. So इसलिए मुझे लगा कुछ कोई और अर्थ है क्या? क्यों वैसे मेरी भाषा में क्यों बोलते हैं ऐसा? नहीं, ये अतिवृष्टि अनावृष्टि ऐसी है. एक्सेस ऑफ एनीथिंग इज अतिवृष्टि आप बोल सकते हैं, और एब्सेंस ऑफ एनीथिंग अनावृष्टि बोल सकते हैं. अनावृष्टि शायद इसलिए ये बहुत इस्तेमाल करते हैं हमारे घरों में, बड़े. इति शब्दः अहं चिन्तयामि तत् कामन्दकः एव. So वर्णितं. what we are saying, what you are confusing between kamandaka and iti. So this iti is different. This iti is different. Iti kamandakah. So thus iti is here. Iti shabda hrasva ikaranta asti atra. So iti, this means thus kamandaka said. Thus. And this iti is dirgha ikaranta shabda. That is itaya. Kintu iti eva. And its meaning is calamities, yeah? Calamities, yes. महोदय, शलभा इत्युक्ते कीटाः. कीटकाः. कीटकाः ते दयन्ति.
पंखयुक्ताः कीटकाः। आम् आम् ते समूहे आगच्छन्ति धान्यान् नष्टं कुर्वन्ति। Not grasshoppers. They come in thousands or in millions, and they just attack the crops. समूहे आम् आम् गुजराती में तीड़ कहेवाय, इंग्लिश में શું કહેવાય મને ખબર નથી. न जानामि आङ्ग्लभाषायां. दृष्टवान् किन्तु यदा ते आगच्छन्ति प्रकाशः एव. It is called locust. Locust, exactly. Thank you. Locust. Locust. अस्तु, तर्हि एतस्मिन् श्लोके कोऽपि सन्देहः वर्तते वा? एकवारं पारायणं कृत्वा वयम् अग्रिमं श्लोके पश्यामः। पुरुषायुषजीविन्यो निरातङ्का निरीतयः यन्मदीयाः प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम्। अस्तु, इदानीं किं वदति? मम राज्ये यत् यत् किमपि शुभम् अस्ति तव कारणे एव अस्ति इति दिलीपः वशिष्ठं वदति। 63rd we have completed, right? 64th. त्वयैवञ्चित्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धः कथन्न स्युः सम्पदो मे निरापदः। त्वयैवञ्चित्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धः कथन्न स्युः सम्पदो मे निरापदः। पुनः एकवारं वदामि शनैः शनैः। त्वयैवञ्चिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धः कथन्न स्युः सम्पदो मे निरापदः। अस्तु, त्वयैवं, त्वया एवं, एवं त्वयैवं चिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धाः कथन्न स्युः सम्पदो मे निरापदः। पदच्छेदः मया कृतः, इदानीं वदन्तु सर्वे। त्वयैव चिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धः कथन्न स्युः सम्पदो मे निरापदः। सकार विसर्गस्य सकार भवति। यदा वयं यतिः न पश्यामः, यति न स्थापयामः तदा स्युः वक्तुं शक्नुमः। यदा यति स्थापयामः चेत् स्युः इति वक्तव्यं, यदि न स्थापयामश्चेत् स्युः सम्पदो कर्तुं शक्नुमः। If we are not putting a stoppage in between the padam, for example, sanubandha kathanna syuhu, I have used a syuhu as a stoppage, yati. So if I don't use a syuhu as a stoppage, sanubandha kathanna syuhu sampado me nirapataha. So if I am continuously doing the parayana of a shloka, so I can use the visargasya sakaradesha. सानुबंधक वो जीवामूल्य है नहीं तो हाँ, सानुबंधः कथन्न स्युः संपदो मे निरापदः। एक एक करके बोलिए सब जी। कृष्ण प्रिया भगिनी आप आरंभ करिए। त्वयैवं चिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धः कथं न स्युः सम्पदो मे निरापदः। उत्तमम्। और कौन बोले? पद्मावती भगिनी वदतु। त्वयैवं चिन्त्यमानस्य गुरुणा ब्रह्मयोगिना सानुबन्धः कथं न स्युः सम्पदो मे निरापदः। पुनः एकवारं वदतु भगिनी।
the yaivam, I can split it, sir. It's difficult to say. No, you don't have to split each and every point, right? When we are writing a padam, so this is the anushtup chanda. So it has been divided into 8 varnam each. So you can take a yati only after 8 varnas. If you take a yati after each and every padam, it becomes difficult for the pronunciation. Yes, sir. If you are making, you are taking a class, if you are making someone understand a particular sentence, then you can do gradually. But we are doing a parayanam now. Yes, yes. Tvayaivam nityamanasya Vam nasti. guruna. Yes, sir. Dhyanena Yes, sir. pashyantu. Dhyanena pashyantu. Ni- Tvayai Chintya. vain chintyamanascha cha jha jha nya. Yakara vaktavyam. Tvayai vain chintyamanasya. Tvayaivam chintyamanasya. Vamna. So this is how I had explained in the Yeah, last yeah. class, right? When there is a Vargiya Vyanjanam following an Anuswara, so we shall utter the pronunciation of the 5th letter of that particular Vargiyam Vargaha. Atra pashyatu chavargasya panchama varnah kaha nya Nya. cha jaja nya. तर्हि अनुस्वारस्य ञ इति उच्चारणं भवेत्. वदतु, प्रयत्नं करोतु. त्वयैवं चिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धः कथं न स्युः सम्पदो मे निरापदः. सानुबन्धः कथं न स्युः सम्पदो मे निरापदः. कथं न स्युः. सानुबन्धः कथं न स्युः. मकारना कथं न स्युः. Yes, yes. Again problem. सानुबन्धः कथं न स्युः सम्पदो मे निरापदः. अवगम्यते खलु? भवती अवगन्तुं शक्नोति वा? कथं वक्तव्यम् इति? आशुतोष महोदय, भवान् वदतु. त्वयैवं चिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धः कथं न स्युः सम्पदो मे निरापदः. उत्तमं. केयूर् महोदय, विवक्षति वा? त्वयैवं चिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धः कथं न स्युः सम्पदो मे निरापदः. पुनः एकवारं वदतु केयूर् महोदय. त्वयैवं चिन्त्यमानस्य त्वया एवम् अस्ति, वयं जानीमः खलु. त्वया एवं चिन्त्यमानस्य, परन्तु कथं वक्तव्यं? त्वयैवं चिन्त्यमानस्य. किञ्चित् क्लिष्टः वर्तते, परन्तु अभ्यासः करणीयः. त्वयैवं चिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धः कथं न स्युः सम्पदो मे निरापदः. You understood what I am trying to put it across, Kevur Mahoday? Yes. When there is a Vargiya Vyanjanam, so there are 25 Vargiya Vyanjanani, Kavarga, Chavarga, Tavarga, Tavarga, Pavarga. So if Anuswar is followed by that any of this the 25 Varnas, so there is we have to Ucharanam, tasya Ucharanam katham bhavet. Panchama Varna of that particular Varga. For example, here, Tvaya evam. Evam, we know that evam iti padam asti atra. Makara asti. Parantu makarasya adau anuswara bhavati. Anuswara sandhi bhavati.
अनन्तरं परसवर्णसन्धि भवति। भवन्तः जानीयुः खलु, परसवर्णसन्धि भवति। यदा परसवर्णसन्धि भवति चेत् तो निश्चयेन पञ्चमस्य वर्णस्य उच्चारणं करणीयम्। Yeah, I'll practice. Yeah. No, this is for all. This is for everyone, not for you. I am generally speaking to for everyone. हाँ, कृष्णप्रिया भगिनी वदतु। त्वयैवैचिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धाः कथं न स्युः सम्पदो मे निरापदः। उत्तमम्। अन्य कोऽपि वक्तुम् इच्छति वा? सत्यामूर्ति भगिनी, मेघना भगिनी, आदौ सत्यामूर्ति भगिनी वदतु, अनन्तरं मेघना भगिनी वदतु। आम्। त्वयैवैचिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धा कथं न स्युः सम्पदो मे निरापदः। उत्तम। So when we are finding that we are not been able to continue our breath for the continuous for all 16 varnas, so we can break at the 8th varna, right? Here for that particular Anushtup Chanda, Sanubandha Kathanna Syuhu, we can write Kathanna Syuhu, Visargasya Ucharanam Karniyam. But if we have that capability of continuously speaking that all 16 varnas in the Anushtup Chanda, so we can continuously do the Parayanam. Sanubandha Kathanna Syuhu Sampado Me Nirapadaha Syus Sampado. Astu. Satya Bhagini Vaktum Ichchati va? वदामि। हाँ, भवानी महोदय, एक निमिषम्। भवानी महोदय वदति, इदानीम् अनन्तरं भवती वदतु। त्वयैव चिन्त्यमानस्य गुरुणा यो ब्रह्मयोनिना सानुबन्धाः कथं न स्युः सम्पदो मे निरापदः। ध्यानेन प्रयत्नं करोतु, शनैः वदतु, उच्चारणं शुद्धं भविष्यति। अहं वदामि वा महोदय? त्वयैव चिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धाः कथं न स्युः सम्पदो मे निरापदः। उत्तमः प्रयत्नः। सत्या भगिनी वदतु। आं महोदय। त्वयैवञ्चिन्त्यमानस्य, नकारस्य उच्चारणं कथं? त्वयैवञ्चिन्त्यमानस्य, आं महोदय। त्वयैवञ्चिन्त्यमानस्य गुरुणा ब्रह्मयोनिना मानुबन्धः कथं न स्युः सम्पदो मे निरापदः। उत्तम। मनोरमा भगिनी प्रयतते वा? आं महोदय। त्वयैचिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धः कथं न स्युः सम्पदो मे निरापदः। अत्र दिलीपः वसिष्ठं वदति, त्वया चिन्त्यमानस्य, तथा माता पुत्रं चिन्तयति, तस्य शुभं कथं भवतु, तस्य सर्वदा तस्य मनसि, तस्याः मनसि चिन्ता भवति, पुत्रस्य सर्वदा रक्षणं भवतु, शुभं भवतु इति। तर्हि कथं तस्य अन्यत्र लेखनं कथं करणीयं, कर्मणि मध्ये कथं तस्य लेखनं करणीयं? मात्रा चिन्त्यमानः पुत्रः, माता के द्वारा चिंता किए जाने वाला पुत्र, माता के द्वारा चिंता किए जाने वाला पुत्र, माता पुत्रं चिन्तयति, परंतु पुत्रः कीदृशः पुत्रः? चिन्त्यमानः पुत्र। कया चिन्त्यमानः? मात्रा
चिन्त्यमानः पुत्रः। समझ में आ गया? कथम अभवत्? त्वया एवं चिन्त्यमानस्य मम, चिन्त्यमानस्य मम, अहम भवान मम माम चिन्तयति, माम सर्वं कुशलं भवेत् इति चिन्तयति मम मनसि, एतेन मम राज्ये अथवा मम प्रजाभ्यः कोऽपि आपदः न आगच्छति। परन्तु अहं कीदृशम् आसीत्, अहं कीदृशः भवामि? भवता चिन्त्यमानः अयम्, आपके द्वारा चिंतित किया हुआ या जो ध्यान में रखा हुआ मैं, कीदृश अहम? भवता चिन्त्यमानः। अत्र षष्ठी विभक्तेः प्रयोगः। त्वया एवं चिन्त्यमानस्य मे संपदः, मम संपदः कथं न स्युः? Why doesn't happen? How? Definitely it will happen in that respect. Sanubandhaha, avichhinnaha, without any destruction, continuous. My sampada is continuously being protected by you being, because you are constantly thinking about me. So, त्वया एवं चिन्त्यमानस्य मम संपदः सानुबन्धाः, सानुबन्धः अविच्छिन्नाः, अविच्छिन्नाः continuous, without any break. Sanubandhaha katham na syuhu. Why should it happen? It will definitely happen in that case, because you are constantly thinking about my health and welfare. So my wealth is always is protected. Nirapadah tatha sanubandhaha ityukte continuously protected, or there is not a destruction or obstruction in that. Okay, now we go to padapadartham. पदच्छेदः कोऽपि कर्तुं शक्नोति वा? चिन्त्यमानः कर्मणि शानच्। हाँ, कर्मणि शानच्, कर्मणि शानच्। हाँ, पदच्छेदः कृष्णप्रिया भगिनी करोति वा? आम् महोदय। त्वं त्वं कुतः अस्ति? त्वया एवं चिन्त्यमानस्य गुरुणा ब्रह्मयोनिना, ब्रह्म समस्तपदमस्ति महोदय। आमां, समस्तपदमस्ति। ब्रह्मयोनिना सानुबन्धाः कथं न स्युः संपदाः मे निरापदः। दकारान्त स्त्रीलिङ्ग शब्द अस्ति सम्पत्। सम्पत्, ओके, अस्तु महोदय। संपदः मे निरापदः। त्वया एवं चिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धाः कथं न स्युः संपदः मे निरापदः। त्वयि भवति सति मम आपदः, मम संपदः कथं निरापदः न भवेयुः इति वदति। पदच्छेदः पश्यामः। त्वया एवं चिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धाः कथं न स्युः संपदः मे निरापदः। सन्धयः विषये कोऽपि वदति वा? आशुतोष महोदय, भवान् प्रयत्नं करोतु। सन्धि एतस्मिन् श्लोके त्वया एवं वृद्धि संधि, गुरुणा ब्रह्मयोनिना कथन न परसवर्ण संधि, संपदो में
विसर्गस्य उत्वं तथा गुणसन्धि भवति। I think that's all. अत्रापि अस्ति खलु सानुबन्धाः अधिकं कथम् सानुबन्धाः उपध्मानीय जिह्वामूलीय जिह्वामूलीय ka and kha if visarga if they are followed after a visarga, so it's called jivamuliya, and pa and fa it's called upadmaniya. महोदय कथन न परसवर्ण वा अनुस्वार संधि na the uchcharanam it's called anunasik sandhi. Anuswara is jo I am telling you there are two type of sandhis involved here. First is katham and then na. Keep this in mind, katham, makara and na. So when makara is followed by a vyanjanam, the makara is converted into the anuswara. So that is the first sandhi, monuswaraha sutram. So that is the first sandhi here happening. But then when the anuswara is followed by a vargiya vyanjanam, na nakarant na shabda asti atra न वर्णः तर्हि पुनः तस्य पंचम वर्णः आदेशः कथं न स्युः उच्चारणेन कथम and na. So this is really anunasik sandhi, and katham itself is an anuswar sandhi. Katham itself is an anuswar sandhi, but katham and na is anunasik sandhi because it is changed in the time of pronunciation only. धन्यवाद। यदा आचार्यः वसिष्ठः माम् एवं स्मरति तदा मम सम्पत्तयः अविच्छिन्नाः कुतः न भवेयुः अवश्यं भवेयुः. Why shouldn't it happen? It will definitely happen because you are already always thinking about me and my welfare. So it will definitely be protected and my wealth will always grow. भावार्थः पश्यामः। हे गुरो सृष्टिकर्तुः ब्रह्मणः पुत्रः अस्मत्कुरुगुरुः त्वम् अस्माकं शत्रूणां दमयिता आपदां निवारयिता प्रजानाञ्च रक्षकः असि। सो ब्रह्मयोनिना ब्रह्मणः योनि ब्रह्मयोनि तस्मात् जायते ब्रह्मयोनि प्रजानाञ्च रक्षकः असि। अतः एव अहम् आपद्भ्यः मुक्तः अस्मि मम प्रजाः च सर्वविध भयेभ्यः मुक्ताः सन्ति। व्रताध्ययन रूपं त्वदीयं धनम् एव अस्मत्कुलस्य बलम्। सो ही टेल्स व्रत अध्ययनं वेदाध्ययनं वा त्वदीय धनम् एव अस्मत्कुलस्य बलम्। तस्मात् मम सम्पदः अविच्छिन्नाः continuous undivided कथं न भवेयुः भवेयुः निश्चयेन एव इत्यर्थः। It will definitely happen. It will definitely is because you are the protector of Manushi and Devi Apadaha Apadam from Pratiharta. The first shloka he tells. अवगम्यते वा? शंका नास्ति खलु अस्मिन्? त्वयैवैचिन्त्यमानस्य गुरुणा ब्रह्मयोनिना सानुबन्धः कथं न स्युः सम्पदो मे निरापदः. Why I am trying to tell you to do the parayanam of the shloka. So this is shloka is to enjoy yourself. Unless and until you do the parayanam properly, you won't be able to enjoy the shloka. It will be just like reading a novel. Because we are not reading a novel, we are doing a parayanam, right? We are reciting something. So for that, you have to do the uchcharanam with bhavas inside. Bhava agacheyuhu. Manasi yavat paryantam bhavaha na tishtanti tavat paryantam
श्लोकानाम् उच्चारणमपि सम्यक् न भवन्ति। एतेन अस्माभिः निश्चयेन उच्चारणं सम्यक् क्रियते। That is why I am stressing on the ucharanam. Why? Because of this purpose only. Because we are not just reading a book, we are कंठस्थि वयम् अस्माकं ये श्लोकानां वयं कंठे स्थापयामः। यदा वयं कंठे स्थापयामः चेत् शनैः शनैः अस्माकं मनसि अपि आगच्छति। आदौ वयं यदा गीतायाः पारायणं भवन्ति सर्वत्र वयं कंठस्थि कुर्मः, श्लोकानां कंठस्थि कुर्मः। यदा कंठस्थि कंठे जायते तथा शनैः शनैः अस्माकं मनसि जायते। मनसि आगच्छति सति अस्माकं हृदि अपि भवति। So this is the different steps. First you do the parayanam so that it will be stays in your kantha. You can speak it eloquently. Then gradually, if you speaking it continuously, it will stay in your brain. It will stay in the memory. And then it will come gradually to the heart, what the Kavi is trying to say. And once you listen it carefully and you do the chintanam, atma chintanam, you will get the rasaswada of the particular shloka. How does what the Kavi wants to say? If what I am trying to say, tvayevam chintamanasi, if I just do the reading, you will not be able to enjoy the shloka. Okay? Astu, tari English meaning, when I am thus taken care of by you, my preceptor, the son of Brahma, and so I am free from all calamities. Why should not my prosperity be uninterrupted? Is the question. Definitely it should not be interrupted. Now Padapadartha, Brahma Yonina, Brahma Putrena, Guruna Tvaya, Kulacharyena, Bhavata Vasishtena. Evam Chintyamanasya, Itham Anudhyayamanasya, Anudhyaya, to think of welfare of someone else. So it is Anudhyaya. If you are thinking of good for someone, it is Anudhyaya. Itham Anudhyayamanasya, Shubhanu Chintakasya, one who is wishes well for everyone. Atha eva Nirapadaha me Vasanamuktasya Apadamuktaha Apattirhahitasya Mama Sampadaha Sampattayaha Sanubandaha Avichinnaha Badharahitaha Kathanna Syuhu Kathanna Bhaveyuhu Bhaveyuhu Nishchena iti Nunameva Bhaveyuhu. Avagantum shakyate va? आम् महोदय। एतस्मिन् कापि शङ्का न वर्तते खलु? नास्ति, शङ्का नास्ति। वाक्यविश्लेषणं विभक्ति क्रियापदं स्युः प्रथमा विभक्तौ सम्पदः सानुबन्धाः सानुबन्धाः सम्पदः विशेषणं तृतीया विभक्तौ त्वया ब्रह्मयोनिना गुरुणा षष्ठी में निरापदः चिन्त्यमानस्य अव्ययानि कथं न एवं। इदानीम् अन्वयः कथं भवति आकांक्षाक्रमेण वयं पश्यामः। कथं न स्युः, when there is a negation in the sentence we always use the nakara na with the kriyapadam na स्युः. कथं न स्युः means स्युः एव निश्चयेन न्यूनमेव। काः स्युः सम्पदः, कीदृश्यः सम्पदः, सानुबन्धाः अविच्छिन्नाः। कस्य सम्पदः, मे सम्पदः। कीदृशस्य मे, निरापदः मे। पुनः कीदृशस्य मे, चिन्त्यमानस्य मे। केन चिन्त्यमानस्य, त्वया चिन्त्यमानस्य। कीदृशेन त्वया, गुरुणा। पुनः कीदृशेन त्वया, ब्रह्मयोनिना। कथं चिन्त्यमानस्य, एवं। So
How do we do the Anvaya? Brahma yonina guruna tvaya evam chintyamanasya nirapadaha me sampadaha sanubandaha kathan na syuhu. ब्रह्म योनिना गुरुणा त्वया एवं चिन्त्यमानस्य निरापदः मे संपदः सानुबन्धः कथं न स्युः. अस्तु, क्लियर् अस्ति खलु? अन्वयः मया लिखितं आशुतोष महोदय प्रश्न अस्ति वा? अनुध्याय का ओरिजिन जो ये बना है शब्द, ये क्या अध्यायति से बना है, किससे बना है? हाँ, शायद हो सकता है ध्यायी धातु होगा और अनु उपसर्ग होगा। अनुध्यायति का मतलब है किसी के बारे में अच्छी चिंता करना, उसके कुशल क्षेम की अच्छा हो उसका, जैसे माता बालक के लिए कर रही है तो अनुध्यायति इति वक्तुं शक्नुमः। एक चिंता होना खराब चिंता हो सकता है कि मेरा फ्यूचर कैसा होगा, ये कहीं होगा कि नहीं, वो खराब चिंता, वो अनुध्याय नहीं कह सकते हम लोग उसको। व्याकरणंशः समासश्च त्वया। इदानीं हम पृच्छामि, एकमेकं पदं विवृणोतु सर्वे सर्वे। त्वया इति पदस्य कथं भवति? केयूर् महोदय भवान् वदति वा? त्वया पदविवरणं करोतु कृपया। त्वया युष्म शब्द षष्ठी एकवचन। षष्ठी वा? त्वया योर्स। तृतीय षष्ठी तृतीय एकवचन। तृतीया एकवचन। So asmad and yushmad shabda are triling shabda. Triling, trishu lingeshu saman. So for all the lingas we can use tvaya and maya or whatever asmad and yushmad shabda. Okay, tvaya. Evam is an avyayam. Chintyamanasya. Kah karoti chintyamanasya. महोदय अहं वदामि वा? हाँ, वदतु पद्मावती भगिनी। आम् महोदय, चिन्त्यमानः, मानः षाणच् प्रत्यये आगच्छति महोदय। चिन्तयति, चिन्तयति, चिन्त्यते। षाणच् प्रत्ययः कुत्र भवति? केभ्य विधीयते? कंटिन्यूअस टेंस आत्मनेपदी धातोः केभ्य विधीयते? आत्मनेपदी धातुभ्यः विधीयते खलु? आत्मनेपदी। चिन्तयति भवती एव उक्तवती, चिन्तयति इति तु परस्मैपदी भवति, कथम् आत्मनेपदी जातम्? तस्य कर्मणि रूपम् आगच्छति महोदय अत्र। कर्मणि षाणचस्य प्रयोगः, कर्मणि षाणजः प्रयोगः। आमां, कर्मणि षाणच् प्रयोगस्य षष्ठी भवति। उत्तमम्, धन्यवादः। अकारान्त पुल्लिंग शब्द चिन्त्यमान तस्य षष्ठी भवति। पुल्लिंग बहुवचन, पुल्लिंग एकवचनं चिन्त्यमानस्य। इदानीं कः पदः अस्ति? गुरुणा। सरलमस्ति, सर्वे कर्तुम् इच्छति। अहं प्रथमवारं प्रयत्नं करोमि महोदय। कृष्णप्रिया बहु कष्टं मया, बहु किमर्थं? मम कक्षायां कष्ट न भवेयुः, कष्टानि न भवेयुः। गुरुः, गुरु उकारान्त पुल्लिंग शब्दः। गुरुणा तृतीय विभक्ति अस्ति। गुरुणा तृतीया विभक्ति एकवचनं। गुरुणा गुरुणा गुरुणेभ्यः, गुरुणा गुरुणाभ्यां, गुरुभ्यां, गुरुभ्यः। तृतीया अस्ति, भ्यः न भवेत्। अन्य कोऽपि मा वदतु, सा प्रयतते खलु। विभक्ति देखिए, विभक्ति नहीं आती। गुरुणा
गुरुणा गुरुभिः गुरुभ्यां गुरुभिः गुरुणा गुरुभ्यां गुरुभिः गुरुणां गुरुभ्यां गुरुभिः गुरुभिः धन्यवादः। तर्हि चिन्त्यमानस्य अकारान्त चिन्त्यमानशब्दः एतत् जातः गुरुणा ब्रह्मयोनिना। मनोरमा भगिनी, मेघना भगिनी वदतु। ब्रह्मयोनि शब्दः एक निमिषं वदतु। ब्रह्मयोनिन् नकारान्त पुल्लिङ्गी शब्दः तृतीया एकवचन ब्रह्मयोनिना। ब्रह्मयोनि कथं भवति? अस्य अर्थः कः? अस्य अर्थः, अस्य पदस्य को अर्थः? ब्रह्मस्य जातः, ब्रह्मात् जातः, ब्रह्मात् जातः, वो तो ब्रह्मपुत्र हो, समझ गया? ब्रह्मणः, ब्रह्मणः योनि, ब्रह्मयोनि, ब्रह्मणः योनि, योनि ही ब्रह्मयोनि। ये षष्ठी तत्पुरुष समास है। आप देखिए, आप इसमें दो तरह से कर सकते हैं, ब्रह्मणः योनि और ब्रह्मा योनि ही यस्य सः, बहुव्रीहि भी है। ब्रह्मा का पुत्र है, तो ब्रह्मा ने अपने आप से सभी को, सप्तर्षि को बनाया था, उसकी कोई माता नहीं थी। तो ब्रह्मा योनि यस्य सः, ब्रह्म से डायरेक्ट उत्पन्न हुए। सब मानसपुत्राः सन्ति। हाँ, मानसपुत्र, हाँ। तत्कारणात् गुरु ब्रह्मणा तृतीया अपि वक्तुं शक्नुमः वा? हाँ, ब्रह्मणा जायते। अब ब्रह्मणा, जब आप जायते शब्द यूज करेंगे तो उसमें जकार दिखेगा आपको, ब्रह्मजः, जैसे वंशे जातः वंशजः। जब आप जायते शब्द यूज करेंगे तो उसमें जकार आएगा शब्द में। इसमें तो आपको जकार दिख नहीं रहा है, नहीं दिख। तो अब आप ब्रह्म योनि जायते आप जो करेंगे तो ब्रह्म योनि ज होगा, ठीक है ना? योनि जः, ब्रह्म योनिना जायते ब्रह्म योनि ज। ते सर्वे तो अयोनिजाः सन्ति। हाँ, तो ब्रह्म योनिना ब्रह्मा योनिः यस्य सः ब्रह्म योनिः, तेन बहुव्रीहि समास इकारांत ब्रह्म योनि शब्द पुल्लिंग तृतीया एकवचन। सानुबन्धाः, समासः समस्तपदमस्त्यत्र। समासः केन पठितः? अनुबन्धेन सहित। सः पूर्वपद बहुव्रीहि समासः। उत्तमम्। तर्हि तस्य विग्रहवाक्यं कथं भवति? बन्धेन सह वचन, अनुबन्धेन सहित, बन्धेन सह, बन्धेन सह, अनुबन्धेन सह, अनुबन्धेन सहित, हाँ, वर्तते इति, अथवा अनुबन्धैः सह वर्तमाना, ठीक है, वर्तमाना। दो तरह से आप उसको कर सकते हैं विग्रह वाक्य। उसको अनुबंधेन सहिता नहीं कर सकते। अनुबंधैः सह वर्तते, सहिता नहीं हो सकता है। अनुबंधैः सह वर्तते इति एक आपको ये हो गया। अनुबंधैः सह वर्तमाना, वर्तमानः वही, वर्तते वर्तमानः एक ही है। आकारांत स्त्रीलिंग प्रथमा बहुवचनम अनुबंधा इति प्रातिपदिकं शब्द प्रातिपदिकं भवति। अनुबंधैः सह वर्तमानाः अथवा अनुबंधैः सह वर्तते इति। दोनों तरफ आप दोनों तरफ विग्रह वाक्य कर सकते हैं। Sorry, and what does anubandha mean? अनुबंधः अविच्छिन्ना नहीं, इसमें तो अनुबंधः कंटिन्यूअस केस है ना, कंटिन्यूअस के हिसाब से है। ओके, अनब्रोकन, ओके, अनब्रोकन।
कथम अव्ययम स्युः स्युः कः वदति? मनोरमा भगिनी वदतु। स्युः अस् धातुः विधिलिङ्ग् लकार प्रथम पुरुष बहुवचनम्। उत्तमम्। When we say as dhatuh, so we do the meaning also. As bhuvi dhatuh. As bhuvi iti dhatuh kartari vidiling pratham purush bahuvachan. अन्यानि पदानि जानन्ति वा? प्रथम पुरुषे अन्यानि पदानि जानन्ति वा? स्युः बहुवचनं बहुवचनं त्रि एकवचनं द्विवचनं कथं भवेत्? अन्य मा वदतु कृपया। स्यात् स्यात् स्यातां स्युः। अन्येभ्य अवसरः दीयतां खलु। So I want everyone to participate in my class. Syat syatam syuhu. Okay. Now in the class I will not just speak myself, I will ask everyone to participate. Okay. Sampadah dakarantah striling shabda prathama bahuvachanam. Me ka vadati? Satya Devi vadati va? Me तथा पलायन्ति सर्वे। अस्मत् शब्दं सप्तमी विभक्ति मम मे आवयोः अस्माकं। सप्तमी कथम् आगच्छति? न षष्ठी सॉरी मम मे आवयोः अस्माकं मयि आवयोः अस्मासु। उत्तमम्। मयि तो सप्तमी अस्ति। हाँ, उन्होंने दोनों ही बताया, षष्ठी सप्तमी दोनों ही रूप बताया, लेकिन मैं मम जैसे बताया उन्होंने दोनों रूप एक साथ में बोले। ऐसे ही हम लोग का पढ़ाई होना चाहिए, जैसे बोलेंगे तो दोनों ही रूप एक साथ में आना चाहिए माइंड में। निरापदः निष्क्रांत चलिए निरापदः बोलिए। कौन बोलेगा? निरापदः। मैंने बोला भी था बीच बीच में। कृष्ण प्रिया भगिनी ट्राई करिए। भवती एव करोतु। निरापदः। निरापदः दकारान्त। हाँ वो तो ठीक है, लेकिन सबसे पहले उसको समस्त पदम को उसका विग्रह वाक्य बताइए कौन सा हो। अन्य कोऽपि मा वदतु, अन्येभ्यः अवसरं कृपया यच्छतु। निरापदः न आपदः तो नहीं है, तत्पुरुष हो गया। हाँ तो ना फिर भी तो अनापद होगा। हाँ अनापद। हाँ अनापद। निरापद तो नहीं होगा। निरापद अव्ययी भाव समास नहीं, सबसे पहले उसका आप विग्रह करिए कैसे हो सकता है। जैसे आपको एक तो निर दिख रहा है ना आगे में, निर और आपद दिख रहा है। हाँ तो निर वो शब्द क्या है? निर जो पदम है वो क्या है? निर जो है न है न। नहीं वो भूल जाएगी। हम लोग जैसे बोलते हैं एक सफिक्स होता है, एक प्रीफिक्स होता है ना इंग्लिश में। हाँ, तो इसको क्या बोलते हैं हम लोग? पूर्व पदम उत्तर पदम। अत्र किम् अस्ति? यदा धातु के पहले कोई रहता है शब्द उसको तो क्या बोलते हैं? जैसे आगच्छति, तो आ जैसे है वो गम धातु के पहले, वो क्या बोलते हैं लोग? उपसर्ग। हाँ उपसर्ग। तो ये उपसर्ग सभी जितने भी उपसर्ग हैं वो अव्यय होते हैं। अव्यय। हाँ अव्यय होते हैं। अव्यय। तो ये जो निर उप जो सभी हैं वो प्र आदि उपसर्ग में आते हैं। हाँ आते तो वो प्रा आदि उपसर्ग के लिए कोई एक समास है ना, प्रादि समास है। हाँ तो ये क्या होगा? तो प्रादि समास में निरापदः प्रादि समास मुझे याद नहीं आ रहा। निर्गतः निर्गता निर्गता से आपद चली गई है वो।
निर्गताः आपदः निर्गताः यस्मात् सः यस्मात् सः अथवा यस्मात् सः अथवा निर्गतः आपद्भ्यः इति निरापदः, आपद से जो निकल गया वो, निकल गया आपद्यः। हाँ। और जिसमें से आपदा निकल गई वो, डिपेंडिंग ऑन द कॉन्टेक्स्ट वी यूज। समासा इज ऑलवेज कॉन्टेक्चुअल। आप एक शब्द देंगे, उसके लिए दो शब्द, बहुत सारे विग्रह हो सकते हैं, लेकिन कौन सा कॉन्टेक्स्ट है वो आपको देखना पड़ेगा। हम लोग के एग्जाम में निरापद शब्द आया तो क्या बोलेंगे? दोनों में से एक भी, दोनों ही बोल सकते, दोनों ही करेक्ट है, लेकिन इन दिस पर्टिकुलर कॉन्टेक्स्ट कौन सा होगा वो आपको देखना पड़ेगा। ठीक है ना? निष्क्रांतः निर्गतः आपद्भ्यः इति निरापद। निरापद तो प्रातिपदिक हुआ, दकारांत निरापद शब्द तस्य षष्ठी विभक्ति। निरापद शब्द की षष्ठी विभक्ति है निरापदः में, वो दिलीप का खुद का विशेषण है। निर्गताः आपदः यस्मात् सः प्रातिबहुव्रीहि समासः। प्रादि समास भी हो, तत्पुरुष भी होगा और प्रादि बहुव्रीहि भी होगा, डिपेंडिंग ऑन विच कॉन्टेक्स्ट यू आर वांटिंग टू यूज इट। धन्यवादः। अस्तु, एतस्मिन् श्लोके कोऽपि सन्देहः वर्तते वा? त्वयैवं चिन्त्यमानस्य गुरुणा ब्रह्म योनिना सानुबन्धः कथन्न स्युः सम्पदो मे निरापदः। अस्तु, पञ्चषष्टितम श्लोकस्य पारायणं कुर्मः, तस्य पठनमपि कुर्मः। समयः अस्ति खलु? वा गन्तुम् इच्छति? मया गन्तव्यं महोदय। अस्तु, तर्हि वयं समापयामः, चिन्ता मास्तु। अग्रिमे वर्गे वयं पठिष्यामः। गन्तुम् आवश्यम्, चिन्ता मास्तु। समयः व्यतीतः, मया न दृष्टः।